वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवहनिनयनं वन्दे मुकुन्दः प्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करं शाम्ब सदाशिवाय नमो नमः। नमस्कारान् अर्पयामि। भगवते नमः। गङ्गे जमुने जय गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु गङ्गादिव्ये नमो नमः। नमस्कारान् अर्पयामि। नमामि गङ्गे तव पादपङ्कजं सुरासुरे वन्दितदिव्यरूपं मुक्तिं च भुक्तिं च ददासि नित्यं भावानुसारेण स्नानं गङ्गादिव्ये नमः। नमस्कारान् अर्पयामि। नमस्करोमि भगवते नमः। भुवस्तानमूर्जे तथातनः महेरणाजिक्षयो वा शिवतमोरसस्य भाजते हनोस्तेर्यो मातरः तस्मारङ्गावैख्याजन्मता पूजनीयथा जनः। महाभगवते नमः। गणपते नमः। शिवाय नमो नमः। नमस्कारान् अर्पयामि। गणपति गजानन भगवान् की जय। ॐ गणेशाय नमः। पाद्योपाद्यं अर्पयामि। गणेशाय नमस्ते। अर्घ्यं मुखे आचमनीयं सर्वाङ्गे स्नानीयं जलम् अर्पयामि। शाम्ब सदाशिवाय नमो नमः। बोल शंकर भगवान की जय। मृत्युंजय महादेव की जय। शिवाय नमः। प्रथमं धूपस्नानं अर्पयामि। महादेवाय नमो नमः। नन्दीश्वराय नमो नमः। गणेशाय नमः। ॐ पय पृथिव्या पय औषधीः पयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशा सन्तु मह्यं। शाम्ब सदाशिवाय नमः। महादेवाय नमः। वैस्नानं अर्पयामि। शिवाय नमः। वैस्नानान्ते शुद्धोदकभिषेकम् अर्पयामि। शुद्धाचमनीयं जलम् अर्पयामि। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। बोल शंकर भगवान की जय। शिवाय नमः। दध्यभिषेकम् अर्पयामि। महादेवाय नमो नमः। ॐ तत्पुरुषाय नमः। दधिग्राव्णोऽकारिखं जिष्णोर्विश्वव्याजिनः सुरभिनो मुखाकृत्प्राणायुगुंथितालिखत शाम्ब सदाशिवाय नमः। द्वितीयं दधिनाभिषेकम् अर्पयामि। शिवाय नमः। दध्यभिषेकान्ते शुद्धोदकभिषेकम् अर्पयामि। शुद्ध आचमनीयं जलम् अर्पयामि। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। साम्ब सदाशिवाय अर्पणमस्तु। महादेवाय नमो नमः। घृताभिषेकम् अर्पयामि। महादेवाय नमो नमः। ॐ साम्ब सदाशिवाय नमः। महादेवाय नमः। घृताभिषेकम् अर्पयामि। घृताभिषेकान्ते शुद्धोदकभिषेकम् अर्पयामि। शुद्धाचमनीयं जलम् अर्पयामि। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। शाम्ब सदाशिवाय नमः। मध्वभिषेकम् अर्पयामि। ॐ मध्वादारिताय ते मधुषदन्तु सिन्धवः माध्वीर्नः सन्तोषधीः मधुलुप्तमुक्तौकशो मधुपार्थिवगुं रजः मधुद्यौरस्तु नः पिता माधुर्ग्रावो भवन्तु नः। शाम्ब सदाशिवाय नमो नमः। मधुनाभिषेकम् अर्पयामि। मधुभिषेकान्ते पुनः शुद्धोदकभिषेकम् अर्पयामि। शुद्धाचमनीयं जलम् अर्पयामि। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। गणेशाय नमः। शिवाय नमः। पागुं रसमुद्रेशगुं सूर्ये सन्तगुं समाहितं वा अपागुं रससिजोरसतं गृहीतो चन्द्राय त्वां जुष्टितमं मा। साम्ब सदाशिवाय नमो नमः। शर्कराभिषेकम् अर्पयामि। शर्कराभिषेकान्ते शुद्धोदकभिषेकम् अर्पयामि। शुद्धाचमनीयं जलम् अर्पयामि। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। शाम्ब सदाशिवाय नमः। महादेवाय नमो नमः। शमदत्पञ्चामृताभिषेकम् अर्पयामि। ॐ पञ्चनद्यः सरस्वतीमपि यं त्रिशतो दशः सरस्वती तु पञ्चदाशो देशे भवत्सरितः पयश्च मे दधि च मे घृतं च मे मधु च मे शक्तिश्च मे शपीतिश्च मे कृतिश्च मे वृतिश्च मे जयत्रं च मे और्विद्यं च मे जगनेन कल्पन्तां। शाम्ब सदाशिवाय नमः। शमदत्पञ्चामृताभिषेकम् अर्पयामि। शमदत्पञ्चामृताभिषेकान्ते शुद्धोदकाभिषेकम् अर्पयामि। शुद्धाचमनीयं जलम् अर्पयामि। शङ्कराय नमो नमः।। पुष्पिणीः बृहस्पते प्रसुस्तात्मानो मुञ्चन्त्वगुंहशः शाम्ब सदाशिवाय नमः। ऋतुर्वफलाभिषेकं निर्वयामि। फलाभिषेकान्ते शुद्धोदकाभिषेकं निर्वयामि। शुद्धाचमनीयं जलं अर्पयामि। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। शाम्ब सदाशिवाय अर्पणमस्तु। परशंकर भगवान की जय। शिवाय नमः। हरिद्राभिषेकं निर्वयामि। ॐ हरिद्रमोथा मदपीतवर्णां सुवासितं चन्दनपारिजातैः अनन्यभावेन समर्पितां ते शम्भो हरिद्रामुरलीकुरुष्व। शाम्ब सदाशिवाय नमः। हरिद्राभिषेकं निर्वयामि। हरिद्राभिषेकान्ते शुद्धोदकाभिषेकं निर्वयामि। शुद्धात्मनीयं जलं अर्पयामि। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। शंकराय नमः। शंकर भगवान की जय। शिवाय नमो नमः। महादेवाय नमो नमः। भस्मोदकाभिषेकं निर्वयामि। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। शाम्ब सदाशिवाय नमो नमः। भस्मोदकाभिषेकं भस्मोदकाभिषेकान्ते शुद्धोदकाभिषेकं निर्वयामि। शुद्धाचमनीयं जलं अर्पयामि। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। शाम्ब सदाशिवाय अर्पणमस्तु। शंकराय नमो नमः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव मृत्योर्मुक्षीयमामृता। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव मृत्योर्मुक्षीयमामृता। शाम्ब सदाशिवाय अर्पणमस्तु। शिवाय नमो नमः। महादेवाय नमः। इक्षुषारभिषेकम् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति शिवो मे अस्तु सदा शिवो मा। शाम्ब सदाशिवाय नमः। शुद्धोदकाभिषेकं निर्वयामि। शुद्धात्मनीयं जलं अर्पयामि। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। शाम्ब सदाशिवाय अर्पणमस्तु। शंकराय नमो नमः। ॐ ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति शिवो मे अस्तु सदा शिवो मे। शाम्ब सदाशिवाय नमः। केशराभिषेकं निर्वयामि। केशराभिषेकान्ते शुद्धोदकाभिषेकं शुद्धाचमनीयं जलं अर्पयामि। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ वागर्धाविव सम्पृक्तौ वागर्धावृतिमत्तये जगतः पितरो वन्दे पार्वती परमेश्वरः। पार्वती परमेश्वराय नमो नमः। नमस्कारान् अर्पयामि। नमस्करोमि। ॐ जुंषः ॐ भूर्भुवस्वः ॐ भगवते शिवाय नमो नमः। महादेवाय नमः। नमस्कारान् निवेदयामि। नमस्ते गणपते त्वमेव प्रदक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं हर्तासि तमेव खल्विदं ब्रह्मासि तम साक्षादात्मासि नित्यं ऋतं भज मे सत्यं भज मे अवतं मां वक्तारं नव श्रोतारं नवदातारं नवधातारम् अवानुजानमव शिष्यं नव पश्चादादौ पुरस्तादौ ज्योतरादादौ धरादा सर्वतो मां पाहि पाहि शुभन्ताद त्वं मां वयहतं चिन्मयहतमानन्दमयहतं ब्रह्मयहतं सच्चिदानन्दादियोऽसि तं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं त्वयि तिष्ठति त्वं भूमिरापो नलो निलो नभः। तं चत्वारि वाक्पदानि तं गुणस्त्रियादीतः तं देहत्रियादीतः तं कालत्रियादीतः तमस्तात्रियादीतः तं मूलाधास्तोऽसि नित्यं तं शक्तिर्यात्मकः तं योगिनो ध्यायन्ति नित्यं तं ब्रह्मा तं विष्णुः तं रुद्रः तमिन्द्रः तमग्निः तं वायुः तं सूर्यः तं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरं गणादिर्पूर्वमुच्चार्यम् अण्णादि तदनन्तरमनुस्वारः वर्धनमन्देरुदस्तं तारेण रुक्तं मे तत्त्वमनुस्वरूपम् गकारः पूर्वरूपमकारो मध्यम रूपमनुस्वारः शान्तरूपं बिन्दुत्तररूपं नादासन्धानं शं शैतासन्धिशेषा गणेषु विद्या गणक्षेद गायत्री छन्दः ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुरहस्तं पाशमाङ्कुशधारिणीं वरदं च हरदं हस्ते बिभ्राणामूषिकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासदं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पेषु पूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यालप्रकृते पुरुषात् परम् एवं ध्यायो नित्यं स योगी योगिनां वरः। नमो व्रातपते नमो गणपते नमः प्रमथपते। नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। गङ्गणपतये नमः। ॐ नमस्ते रुद्रमन्यहोदोदिघवे नमः वाभ्यामत्ते नमः जाते रुद्रशिवादनूर्घोरावापकाशिनी दयानस्तनुवासं तमया गृशन्ताविजागजी जामिघुं गृह्णन्तहस्ते विवर्गस्तवे शिवाङ्घ्रिततां कुरुमाहि पुंसि पुरुषं जगदा शिवेन वत्सा त्वा गिरिशाजावदामसीम् जनानः सर्वमिजगदक्ष्मगुं सुमना सतत्यभोजनधिवक्तापसमोदभ्योऽभिगृहैः सर्वाण्यं भः सर्वासु जातधान्योदराजीपरासुवः अशोचस्ताम्रोऽरुणसमप्रभुष्मङ्गलः चैतेन गुरुद्रावितो वेघागुं हेणीमहे असोजो वसर्पतिनीलग्रीवो विलोहितः उदयनं गोपादिशन्नरिषन्नुराजहसनिष्ठो मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षामिरुघेतो जयस्तत्त्वानुवन्तेभ्यो करन्नमः। प्रमुञ्च धर्मरस्त्वयोरात्यवजां माजासितस्तगवापराता भगवोपाविजन्धनु कपर्दिनो शल्यो बाणवादनेशन्यशिजाय्वापृष्टिनिगङ्गदे जाते हेतिर्मेदुष्टमहस्ते बहुवते धनुतयास्मान् विशुते क्ष्मया परिभुजः परते धनुमनोहेति स्माधोस्वार्यवतनिशीशल्यानामुखा शिवो न शुमना भवनमस्तायधाय नाददादिष्णुवाभ्यामुत्ते नो वाभ्यादवधर्मदेवानो महन्तपदमानोर्भकं मानुक्षन्तपदमानुक्षितं वा मानवधेः पितरं मोदमात्रं मानः प्रियास्तन्नो रुद्रेरिकः। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। शाम्बशरा शिवाय अर्पणमस्तु महादेवाय अर्पणमस्तु। गङ्गातरङ्गरमणीय जटाकलापं गौरी निरन्तरविभूषितवामभागं नारायण प्रियपदापमदोपहारं वाराणसी कुलपतिं भज विश्वनाथं वाराणसी कुलपतिं भज विश्वनाथं। साम्बशरा शिवाय अर्पणमस्तु। बोल शंकर भगवान की जय। गंगा सिंधु सरस्वती जमुना गोदावरी नर्मदा कावेरी शरयू महेंद्र तनया चरमणवती वेदिका क्षिप्रा वेत्रवती महासुरनदी ख्याता जया गण्डकी पूर्णा पूर्णजले समुद्रसहिता कुर्यात् सदा मङ्गलं कुर्यात् सदा मङ्गलं। शाम्ब सदा शिवाय अर्पणमस्तु। महादेवाय नमो नमः। शाम्ब सदा शिवाय नमो नमः। शुद्धोदकभिषेकं अर्पयामि। शुद्धाचमनीयं जलं निवेदयामि। महादेवाय अर्पणमस्तु। जय भोलेनाथ। ॐ महादेवाय अर्पणमस्तु। आप सभी को आचार्य पूरन तिवारी का नमस्कार। आप सभी ने भगवान शिव का अभिषेक का दर्शन किया। अभी 15 मिनट बाद फिर से आप भगवान शिव के दर्शन कर पाएंगे। तब तक के लिए आप सभी को जय श्री राम। 15 मिनट बाद फिर से आप दर्शन करें। जय श्री राम।